महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्हर्यजनिष्ठ दक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला वज्रपाणिर्गुहा मातरिश्वा ब्रह्मेन्द्रः पुनर्गुहा सकला मायया च पुरुश्चैषा विश्वमातादिविद्योम। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरते। नमस्ते अस्तु भगवते मातरस्मान् पाहि सर्वतः। सैषाष्टो वसवः सैषेकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिषीं कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवाम्। व्यधिकारसंयुक्तं वितिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ते परमानन्दा मया ज्ञानाम्बुराशयः। वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वां श्रोत्रबिन्दु संयुक्तष्टा तृतीयकः। नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वाणकोणः स्यान्महानन्दानन्ददायकः। हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम्